गुरु परब्रह्म परमात्मा स्तोत्रम्। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः स्वप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्दघने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः स्वप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्दघने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः स्वप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्दघने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः स्वप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्दघने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः स्वप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्दघने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः
सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति। वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि। आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे। आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः। आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति। वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि। आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे। आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः। आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति। वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि। आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे। आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः। आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति। वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि। आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे। आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः। आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः। माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति। वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि। आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे। आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा। जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः। आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः। संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः।
माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे आस्तां भविष्यतिर्नित्यं स्ववात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्ववात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण सन्न्यासः सप्रकीर्तितः सन्न्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे आस्तां भविष्यतिर्नित्यं स्ववात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्ववात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण सन्न्यासः सप्रकीर्तितः सन्न्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे आस्तां भविष्यतिर्नित्यं स्ववात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्ववात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण सन्न्यासः सप्रकीर्तितः सन्न्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे आस्तां भविष्यतिर्नित्यं स्ववात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्ववात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण सन्न्यासः सप्रकीर्तितः सन्न्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानन्द घने शुभे आस्तां भविष्यतिर्नित्यं स्ववात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्ववात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण सन्न्यासः सप्रकीर्तितः सन्न्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत्सर्वं तस्य स्याद सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः
परिशुद्ध पराकाशे चिदानंद घने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानंद घने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानंद घने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानंद घने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा जगत्कारणं नित्यं ब्रह्मैवास्ति निचितरतः आनन्दघनरूपं यत् ज्ञात्वा तत्त्वात्मरूपतः सवान्यत् सर्वं परित्यज्य स्वात्ममात्रतया स्थितिः सच्चिदानन्दरूपेण संन्यासः सप्रकीर्तितः संन्यासी स्वात्मयात्रो हि नित्यं ब्रह्मात्मरूपतः माया जीवो जगद्व्यापी प्रसन्नपि न पश्यति वन्ध्या कुमारवत् सर्वं तस्य स्याद् सदैव हि आनन्दघनरूपोऽस निर्विकल्प सदा शुचिः परिशुद्ध पराकाशे चिदानंद घने शुभे आस्तां भविष्यतिर्नित्यं स्वात्ममात्रतया सदा इति श्री गुरु परब्रह्म परमात्मा स्तोत्रम् श्री गुरुदेवार्पणमस्तु। ओम श्री गुरुदेवाय नमः।